ओम श्री परमात्मने नमः। अथ श्रीमद्वाल्मीकीये रामायणे बालकाण्डे षष्ठः सर्गः। तस्याम् पुर्यामयोऽध्यायाम् वेदवित्सर्वसङ्ग्रहः। दीर्घदर्शी महातेजाः पौरजानपदप्रियः। इक्ष्वाकूणामतिरथो यज्वा धर्मपरो वशी। महर्षिकल्पो राजर्षिस्त्रिषु लोकेषु विश्रुतः। बलवान् निहता मित्रो मित्रवान् विजितेन्द्रियः। धनैश्च सञ्चयैश्चान्यैः शक्रवैः श्रवणोपमः। यथा मनुर्महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा लोकस्य परिरक्षिता। तेन सत्याभिसन्धेन त्रिवर्गमनुतिष्ठता। पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती। तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः। नरास्तुष्टा धनैः स्वैः स्वैर्लुब्धाः सत्यवादिनः। नाल्पसन्निचयः कश्चिदासीत्तस्मिन् पुरोत्तमे। कुटुम्बीयो ह्यसिद्धार्थो गवाश्वधनधान्यवान्। कामी वा न कदर्यो वा नृशंसः पुरुषः क्वचित्। द्रष्टुम् शक्यमयोऽध्यायाम् नाविद्वान्न च नास्तिकः। सर्वे नराश्च नार्यश्च धर्मशीलाः सुसंयताः। मुदिताः शीलवृत्ताभ्याम् महर्षय इवामलाः। नाकुण्डली नामुकुटी नास्रग्वी नाल्पभोगवान्। नामृष्टो न नलिप्ताङ्गो नासुगन्धश्च विद्यते। नामृष्टभोजी नादाता नाप्यनङ्गदनिष्कधृक्। नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान्। नानाहिताग्निर्नायज्वा न क्षुद्रो वा न तस्करः। कश्चिदासीदयोऽध्यायाम् न चावृत्तो न सङ्गरः। स्वकर्म निरता नित्यम् ब्राह्मणा विजितेन्द्रियाः। दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे। नास्तिको नानृती वापि न कश्चिदबहुः श्रुतः। नासूयको न चाशक्तो नाविद्वान् विद्यते क्वचित्। नाषडङ्गविदत्रास्ति नाव्रतो नासहस्रदः। न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन। कश्चिन्नरो वा नारी वा नाश्रीमान्नाप्यरूपवान्। द्रष्टुम् शक्यमयोऽध्यायाम् नापि राजन्यभक्तिमान्। वर्णेष्वग्र्यचतुर्थेषु देवतातिथिपूजकाः। कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः। दीर्घायुषो नराः सर्वे धर्मम् सत्यम् च संश्रिताः। सहिताः पुत्रपौत्रैश्च नित्यम् स्त्रीभिः पुरोत्तमे। क्षत्रम् ब्रह्ममुखम् चासीद्वैश्याः क्षत्रमनुव्रताः। शूद्राः स्वकर्मनिरता स्त्रीन् वर्णानुपचारिणः। सा तेनेक्ष्वाकुनाथेन पुरीषु परिरक्षिता। यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता। योधानामग्निकल्पानाम् पेशलानाममर्षिणाम्। सम्पूर्णाकृतविद्यानाम् गुहाकेसरिणामिव। काम्बोजविषये जातैर्बाह्लीकैश्च हयोत्तमैः। वनायुजैर्नदीजैश्च पूर्णा हरिहयोत्तमैः। विन्ध्यपर्वतजैर्मत्तैः पूर्णा हैमवतैरपि। मदान्वितैरतिबलैर्मातङ्गैः पर्वतोपमैः। ऐरावतकुलीनैश्च महापद्मकुलैस्तथा। अञ्जनादपि निष्क्रान्तैर्वामनादपि च द्विपैः। भद्रैर्मन्द्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा। भद्रमन्द्रैर्भद्रमृगैर्मृगमन्द्रैश्च सा पुरी। नित्यमत्तैः सदा पूर्णा नागैरचलसन्निभैः। सा योजने द्वे च भूयः सत्यनामा प्रकाशते। यस्याम् दशरथो राजा वसञ्जगदपालयत्। ताम् पुरीं स महातेजा राजा दशरथो महान्। शशास शमिता मित्रो नक्षत्राणीव चन्द्रमाः। ताम् सत्यनामा दृढतोरणार्गलाम्। गृहैर्विचित्रैरुपशोभिताम् शिवाम्। पुरीमयोध्याम् नृसहस्रसङ्कुलाम् शशास वै शक्रसमो महीपतिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षष्ठः सर्गः। श्रीसीतारामचन्द्रार्पणमस्तु।